हरि ओं नमः सर्वेभ्यः। अद्य व्याकरणशास्त्रप्रवेशकक्षायाः पञ्चचत्वारिंशत् दिनम्। अग्रे शी तुक् इति अग्रिमं सूत्रम्। अत्र पदद्वयं शी इति सप्तमी एकवचनान्तं रूपं, तुक् इति आगमः प्रथमा एकवचनान्तं रूपम्। अत्र साक्षात् अवगम्यते, पदार्थं विना साक्षात् अवगम्यते। अत्र वा इति वा इति विकल्पेन भवति इति अर्थः। पुनः नः इत्यस्य अनुवर्तनं भवति। कः अर्थः? शी इत्यनेन शकारे परे तुगागमः विकल्पेन नकारस्य स्थाने भवति इति अर्थः। यत्र नकारः प्लस् शकारः भवति तत्र तुगागमः विकल्पेन भवति। पुनः अत्र कुत्र भवति विकल्पेन? अत्र विशेषः कश्चन वर्तते। अत्र तुग् आगमः किदागमः अस्ति। किदागमः अन्त्यवयवः भवति, स्थानिनः अन्त्यवयवः भवति। अत्र स्थानी कः अस्ति? अत्र नकारस्य स्थाने इति उक्तम्। अतः नः इति इत्यस्य नकारस्य स्थाने इति स्वीकृतं। किमर्थम् इति चेत् पूर्वतनसूत्रं पश्यामः चेत् तत्र नश्च इत्यत्र नः इति पञ्चम्यन्तं रूपम्, अस्मिन् सूत्रे तदेव पदं षष्ट्यन्तं रूपं, तस्य षष्ट्यन्तं रूपं षष्ट्यर्थं स्वीक्रियते। अत्र पूर्वस्मिन् सूत्रे नः सहैव शब्दः, अत्रापि नः सहैव शब्दः। पूर्वत्र तत्र पञ्चमी रूपं स्वीक्रियते। पञ्चमी रूपं स्वीक्रियते तस्य अर्थः स्वीक्रियते, यथा नकारात् परम् इति। अत्र पुनः नः एव अत्रापि अनुवर्तते, परन्तु अत्र षष्ठी अर्थः स्वीक्रियते, अतः नकारस्य स्थाने इति भवति। अतः एतदपि एकं स्मर्तव्यं। यदा यदा यत्र यत्र अनुवर्तनं भवति तत्र विभक्तिः सा एव विभक्तिः, यत्र पूर्वतनसूत्रे या विभक्तिः प्रयुक्ता अस्ति सा एव विभक्तिः अग्रिमसूत्रेषु अपि भवति इति नास्ति। अत्र अर्थपरिवर्तनं भवति। एतद् व्याख्यानुसारेण एव ज्ञायते। अतः अत्र शीतुक् इत्यत्र नः इत्येतत् षष्ठीरूपं, न तु पञ्चमी। परन्तु पूर्वतनसूत्रे पञ्चमी रूपं, यथा तत्र षष्ठी भवति चेत् तत्र दृढागमः नकारस्य भवति, तत्र दोषः भवति। परन्तु अत्र पञ्चमी स्वीक्रियते चेत् तर्हि तुगागमः शकारस्य भवति। परन्तु तथा मा भूत्, नकारस्य एव तुगागमः भवति इति कारणेन अत्र नः इत्यस्य षष्ट्यर्थः स्वीक्रियते। यदि अत्र कस्य स्थानित्वं भवति इत्यत्र प्रश्नः क्लेशः अस्ति, किञ्चित् आफ्लैन् किञ्चित् चिन्तनं कुर्वन्तु, अवगम्यते। अस्तु, इदानीम् उदाहरणमेकं पश्यामः। अत्र सन् शम्भुः। अत्र सन् इति पदान्ते नकारः अस्ति, नकारात् परं शकारः वर्तते, पुनः नकारः स्थानी भवति, अतः तुगागमः नकारस्य अवयवः अन्त्यवयवः भवति। अतः सन् तुक् इस् one set and शम्भु इस् another set। पुनः तुगागमस्य हलन्त्यम् इत्यनेन ककारस्य लोपः, उच्चारणार्थत्वेन तत्र उकारस्य लोपः, पुनः तकारः अवशिष्यते, सन्तकारः शम्भुः। पुनः तत्र शुत्वं भवति, तकारस्य चकारादेशः, अतः सन् चकारः शम्भुः। पुनः नकारस्य अपि शुत्वं भवति, अतः नकारस्य तत्तुल्य चवर्ग पञ्चमः तत्र आदेशः भवति, ञकारः, अतः सै प्लस् चकारः प्लस् शम्भुः। पुनः तत्र योजयामश्चेत् तत्र संशम्भुः पुनः शंशम्भुः इति रूपं भवति। यदि अत्र विकल्पेन तुगागमः न भवति तदानीमपि नकारस्य शुत्वं भवति, अतः तत्र शकारः अस्ति, अतः शंशम्भुः संशम्भुः इति रूपद्वयं भवति। अत्र विशेषः कः चेत् पुनः षष्ठोटी इति एकं सूत्रं पूर्वम् अस्माभिः दृष्टं।
तत्र शकारस्य छकारादेशः विकल्पेन भवितुम् अर्हति क्वचित्, तदपि वयं तथा पश्यामः चेत् तत्र शकारस्य छकारादेशः विकल्पेन भवति। अतः पुनः रूपद्वयं, यत्र शकारः अस्ति तत्र छकारः इदानीम्, अतः सञ्छम्भुः छञ्छम्भुः इति रूपद्वयं भवति। अतः चत्वारि रूपाणि भवन्ति अत्र। पुनः अत्र अन्यदेकम् उदाहरणं भवान् शेते इत्यत्रापि पुनः तथैव तत्रापि चत्वारि रूपाणि भवन्ति। भवान् शेते, भवान् शेते, भवान् छेते, भवान् छेते, एवं चत्वारि रूपाणि भवन्ति। अस्तु, पुनः एकवारं वदतु महोदय, नः पञ्चमी षष्ठी इत्यत्र विवरणम्। अस्तु, अत्र मया किम् उक्तं, पूर्वत्र नश्च इत्यत्र नः इत्यस्य पञ्चमी रूपं स्वीकृतं, यतः नकारात् परम् इति अर्थः तत्र स्वीक्रियते। तदानीमेव विप्रतिषेधे सकारस्य स्थानित्वं भवति, ततः परं सकारस्य धुडागमः भवति, तद्वयं दृष्टवन्तः। अत्र नः इत्येतत् अत्र पञ्चमी न भवति, अत्र षष्ठी भवति। सर्वत्र सामान्यतया एतावत्पर्यन्तं यदि कश्चन शब्दः पूर्वतनसूत्रात् अनुवर्तते, सः शब्दः अथवा तत्पदं पूर्वतनसूत्रे यस्यां विभक्त्याम् आसीत् तस्यामेव विभक्त्याम् अत्र अनुवर्तनमपि भवति, परन्तु अत्र तथा न भवति। अत्र अनुवर्तने पूर्वस्मिन् सूत्रे तत्र नः इत्यत्र पञ्चमविभक्तिः आसीत्, परन्तु सा एव विभक्तिः अत्र स्वीक्रियते चेत् अत्र नकारात् परम् इति अर्थः भवति। नकारात् परं शकारे परे इति भवति चेत् पुनः विप्रतिषेधे परं कार्यम् इत्यनेन शकारस्य स्थानित्वं भवति। पुनः शकारस्य स्थानित्वं भवति चेत् तुगागमः आद्यन्तौ टकितौ इत्यनेन तुगागमः अन्त्यवयवः भवति, अतः शकारस्य अन्ते भवति, अतः शकारात् परं तुगागमः भवति। परन्तु अत्र वस्तुतः सन् शकारः प्लस् तुगागमः अम्बुः तथा भवति, परन्तु तथा न भवेत् इति कारणेन अत्र नकारस्य षष्ठी अर्थः स्वीक्रियते, अतः नकारः स्थानि भवति। यदि षष्ठी अर्थः स्वीक्रियते चेत् तत्र विप्रतिषेधः न भवति, साक्षात् स्थानिबोधः भवति। अतः नकारस्य स्थानित्वे नकारस्य तुगागमः अन्त्यवयवः भवति, अतः सन् प्लस् तुक् प्लस् शम्भु इति रूपं भवति। परन्तु एतादृशं षष्ठी अर्थं पूर्वस्मिन् सूत्रे स्वीकुर्मः चेत् तत्र दुढागमः नकारस्य दुढागमः भवति। दुढागमः आद्यवयवः भवति इति कारणेन नकारात् पूर्वं भवेत्। तत्र पुनः किम् उदाहरणम् आसीत्, सन् सः इत्यत्र नकारात् पूर्वम् अभविष्यत् दुढागमः, तदानीं सा धुट् नकारः सः, तथा दुडागमः अकारनकारयोः मध्ये अत्र भवेत्, अत्र भविष्यत्, अतः तथा मा भूत् इति कारणेन अत्र पञ्चमी अर्थः, अग्रे षष्ठी अर्थः अपि स्वीक्रियते। अस्तु, धन्यवादः। वयम् अग्रिमकक्षायां मिलिष्यामः।